भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वम् इति यः तदैव त्वं तस्मै दिशसि निजसायुजपदवीं। मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्।